श्रीमतः पत्तनगोत्रोद्भवस्य वेंकट अखिलनामधेयस्य श्रीरतानामधेयस्य यजमानस्य सहकुटुम्बस्य क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सूर्यादीनां नवानां ग्रहाणां अत्यवता अतिथ्य आनुमोदता फलसिद्ध्यर्थं चपटी बाबा ये तनो मदीयो द्वाहविधो निर्गतः प्रत्यूहेन मधुपक्क योग्यता सिद्धिद्वारा पाणिग्रहण आर्क्षं करिष्यमाणा तदंग गणपति देवता पूजनञ्च करिष्ये तदंगत्वेन कलश आराधनं करिष्ये कलशस्य मुखे विष्णुः कण्ठे रत्नसमाश्रितः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणाः स्तुताः मोक्षौ सागरः सर्वे सप्तद्वीपा वसुन्धरा अद्वैतो धनिर्वेद सामवेदो धर्मणः अङ्गैश्च सहिताः सर्वे अर्काम्बो समाश्रिताः आकाशेन सुधावते परिद्धे मुख्ये यज्ञेषु वर्धते आपोवाकटकं सर्वं विस्ताभूतान्यप प्राणाव आपः आपो नवापो अमृतवापः सम्राडापो विराडाप स्वराडापः सन्धावित्यापो ज्योतिर्वित्यापो यजोवित्यापः सत्यवापः सत्वा देवता आपो भोर्भवस्वरा भवो गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी